नमो नमः नमः सर्वेभ्यः मित्राणि भवतां समेषां हार्दं स्वागतम्। अधुना वयम् आरण्यकम् इत्यमुं विषयम् आधारीकृत्य ईषत् आलोचयामः। अत्र 25 प्रश्नाः वर्तन्ते। प्रत्येकमपि प्रश्नः परीक्षायै उपयोगी अस्ति। अतः भवन्तः किञ्चित् ससावधानं पश्यन्तु, येन भवतां सफलतायै अयम् उपकाराय कल्पेत। अस्तु मित्राणि, आरभामहे। तर्हि प्रथमः प्रश्नः आगच्छति, अरण्यकं केन आश्रमेण सम्बद्धम् अस्ति? तर्हि गृहस्थाश्रमेण, वानप्रस्थाश्रमेण, ब्रह्मचर्याश्रमेण, लोकाश्रमेण इति चत्वारः विकल्पाः सन्ति। तर्हि एतस्य सम्यक् उत्तरं भवति वानप्रस्थाश्रमेण। आरण्यकं वानप्रस्थाश्रमेण सम्बद्धं वर्तते। अरण्ये एव पाठ्यत्वात् आरण्यकम् इति रीयते। कस्य इयम् उक्तिः? अरण्ये एव पठनकारणेन एतत् आरण्यकम् इति ईर्यते। ईर्यते नाम कथ्यते। परन्तु एषा उक्तिः कुत्र वर्तते? कस्य इयम् उक्तिः? शौनकस्य, सायणस्य, याज्ञवल्क्यस्य, पाणिनेः। तर्हि एतस्य उत्तरं भवति सायणस्य। तर्हि सायणमुनिः तत्र तैत्तिरीय आरण्यकस्य भाष्ये एव एतत् लिखितवान् यत् अरण्ये एव पाठ्यत्वात् आरण्यकम् इति रीयते। पुनः तत्र अरण्ये अनुच्यमानत्वात् आरण्यकं कथ्यते। अरण्ये अध्ययनात् एव आरण्यकम् उदाहृतम् इति बहुभिः विद्वद्भिः उक्तं वर्तते। तदनन्तरं प्रश्नः अस्ति, सम्प्रति कति आरण्यकग्रन्थाः समुपलभ्यन्ते? नैके ग्रन्थाः यद्यपि वर्तन्ते, परन्तु इदानीं वर्तमानकाले कति आरण्यकग्रन्थाः समुपलभ्यन्ते? तर्हि एतस्य उत्तरं भवति 6। एतस्य उत्तरं 6, नाम इदानीं 6 आरण्यकग्रन्थाः समुपलभ्यन्ते। एतदेव सम्यक्। तदनु प्रश्नः अस्ति, बृहदारण्यकं केन वेदेन सह सम्बद्धं वर्तते? बृहदारण्यकं पश्यतु, बृहदारण्यक उपनिषदपि अस्ति। उपनिषद् नाम्ना एव प्रसिद्धं वर्तते, परन्तु बृहदारण्यकमपि अस्ति। एतत् ऋग्वेदेन, यजुर्वेदेन, सामवेदेन, अथर्ववेदेन इति अस्ति। विकल्पेषु यजुर्वेदेन सम्बद्धम् अस्ति आरण्यकमिदं। तर्हि बृहदारण्यकं यजुर्वेदस्य अस्ति। वस्तुतः बृहदारण्यकं शुक्लयजुर्वेदे वर्तते। ऐतरेय आरण्यकं केन वेदेन सह सम्बद्धम्? ऐतरेय, पश्यतु, ऐतरेय ब्राह्मणग्रन्थः अपि अस्ति। तर्हि ऐतरेय आरण्यकम् अपि केन वेदेन सम्बद्धं स्यात्? ऋग्वेदेन। तस्य उत्तरं ऋग्वेदः भवति। तदनन्तरं प्रश्नः अस्ति, कस्य वेदस्य आरण्यकं नास्ति? प्रमुखः प्रश्नः, बहुवारं नेट् परीक्षायाम् आगतमस्ति। कस्य वेदस्य आरण्यकग्रन्थः नास्ति? तर्हि एतस्य उत्तरं भवति अथर्ववेदस्य। अथर्ववेदस्य एकोपि आरण्यकग्रन्थः नास्ति। एकमपि आरण्यकं न विद्यते। पुनः छान्दोग्योपनिषद्दः कतमे अध्याये छान्दोग्यारण्यकं वर्तते? पश्यतु, छान्दोग्यारण्यकं वस्तुतः छान्दोग्योपनिषदः प्रथम अध्यायः वर्तते। छान्दोग्योपनिषदः उपनिषद् तत्र सामवेदस्य अस्ति। सामवेदस्य प्रथमे अध्याये ये अंशाः सन्ति ते अंशाः आरण्यकत्वेन परिगण्यन्ते। छान्दोग्यारण्यकं छान्दोग्योपनिषदः प्रथमे अध्याये वर्तते। तदनन्तरं प्रश्नः अस्ति, मैत्रायणी आरण्यके कति प्रपाठकाः वर्तन्ते? मैत्रायणी आरण्यक, पश्यतु, तैत्तिरीय, मैत्रायणी, कठ, कपिष्ठल इति शाखाः सन्ति कृष्णयजुर्वेदस्य। तर्हि मैत्रायणी आरण्यक अपि तत्र यजुर्वेदस्य एव आरण्यकग्रन्थः अस्ति, परन्तु तत्र कति प्रपाठकाः, भागाः, प्रपाठकाः वर्तन्ते? तर्हि मैत्रायणी आरण्यकस्य प्रपाठकसङ्ख्या 7 वर्तते। एतस्य उत्तरं भवति 7। नाम एवमपि प्रश्नः भवति, कस्य आरण्यकस्य कति प्रपाठकाः सन्ति? तत्तत् स्थलेषु भवताम् अवधानं भवतु। यजुर्वेदीयम् आरण्यकं नास्ति। यजुर्वेदीयम् आरण्यकं पश्यतु, यजुर्वेदस्य आरण्यकं शुक्लयजुर्वेदस्य बृहदारण्यकम् अस्ति, तैत्तिरीय आरण्यकमपि वर्तते, मैत्रायणी आरण्यकमपि अस्ति, परन्तु साङ्ख्यायन आरण्यकं तु यजुर्वेदीयं नास्ति। एतत्तु ऋग्वेदस्य अस्ति, ऋग्वेदस्य। तर्हि एतस्य उत्तरं किं भवति? यजुर्वेदीयम् आरण्यकं न वर्तते, किं? साङ्ख्यायन आरण्यकं। तर्हि अत्र एवं प्रश्नः भवितुम्, अत्र पश्यतु, अत्र यजुर्वेदस्य त्रयः आरण्यकग्रन्थाः समुपलभ्यन्ते। साङ्ख्यायनारण्यकं ऋग्वेदस्य वर्तते। एवमपि प्रश्नः भवितुम् अर्हति। तैत्तिरीय आरण्यके कति प्रपाठकाः वर्तन्ते?
तैत्तिरीयारण्यके कति प्रपाठकसङ्ख्या तर्हि तैत्तिरीयारण्यकं वयं पश्यामः चेत् तत्र 10 प्रपाठकाः सन्ति 10सु भागेषु विभक्तं वर्तते इदम् आरण्यकं तर्हि तैत्तिरीयारण्यके 10 प्रपाठकाः सन्ति रहस्यपदेन गृह्यते एतत् प्रमुखः प्रश्नः मोस्ट् इम्पोर्टेण्ट् क्वश्चिन् भवति रहस्य इति पदेन कस्य ग्रहणं भवति संहिता ब्राह्मणः आरण्यकम् उपनिषद् वस्तुतः आरण्यकं गृह्यते रहस्यपदेन अत्र गूढविषयाः आध्यात्मिकतत्त्वानि तत्र उपनिबद्धानि सन्ति अतः रहस्य इति आख्यात्वेन आरण्यकस्य ग्रहणं भवति आरण्यके वर्तते वैज्ञानिकतत्त्वम् आध्यात्मिकता निर्गुणब्रह्मविषयः नाट्यतत्त्वम् एकम् एतत् भवद्भिः चिन्तनीयं यत् आरण्यकं यत् अस्ति तत् उपनिषदः पूर्वं वस्तुतः संहिता ब्राह्मण आरण्यकम् उपनिषद् इति अस्ति तर्हि ब्राह्मणग्रन्थेभ्यः परम् आरण्यकस्य सृष्टिः उपनिषदः पूर्वम् आरण्यकस्य सृष्टिः तर्हि आरण्यकं किमर्थम् आगतं ब्राह्मणग्रन्थेषु ये विषयाः समुदिष्टाः आसन् तेषां विषयाणाम् आध्यात्मिकविचारः अत्र कृतम् अध्यात्मपरकः विषयः एव उक्तः अस्ति अतः आध्यात्मिकता आरण्यके वर्तते प्राणविद्यायाः प्रतिपादकम् आरण्यकं किमस्ति प्राणविद्यायाः प्रतिपादकम् आरण्यकं किं बृहदारण्यकं तैत्तिरीयारण्यकं साङ्ख्यायनारण्यकम् ऐतरेयारण्यकं तर्हि प्राणविद्यायाः प्रतिपादकमस्ति ऐतरेयारण्यकं ऋग्वेदस्य वर्तते तत्र इतोपि महाव्रतविषये तत्र किञ्चित् भवन्तः लिखन्तु महाव्रतविषये अपि तत्र ऐतरेयारण्यके अस्ति पुनः तत्र पुरुषस्य विवेचनं पुरुषः कः सः एव वर्तते शक्तिः वस्तुतः प्रकृतिपुरुषयोः मेलनेनैव जगत् सृज्यते तर्हि एतत् सर्वं पुरुषस्य महत्त्वं तत्र प्रतिपादितं पुनः प्राणविद्याविषये तु प्रमुखतया विचारः अस्ति 5 भागेषु विभक्तम् अस्ति इदम् आरण्यकम् पुनः बृहदारण्यकस्य प्रवक्ता वर्तते बृहदारण्यकस्य प्रवक्ता प्रवक्ता कः जैमिनी गुणः साङ्ख्यायन याज्ञवल्क्यः सौनकः तर्हि बृहदारण्यकः कुत्र अस्ति शुक्लयजुर्वेदस्य तर्हि शुक्लयजुर्वेदस्य याज्ञवल्क्यः इति अस्ति एव वयं जानीमः तर्हि अस्य बृहदारण्यकस्य अपि प्रवक्ता अस्ति याज्ञवल्क्यः तर्हि एतस्य उत्तरं भवति याज्ञवल्क्यः इति गुणः साङ्ख्यायन इति एकमस्ति गुणः साङ्ख्यायन तु साङ्ख्यायन आरण्यकस्य प्रवक्ता वर्तते तदनन्तरं प्रश्नः अस्ति तवल्कार आरण्यकस्य प्रवक्ता तवल्कार कुत्र अस्ति तवल्कार आरण्यकं तु सामवेदस्य तत्र तवल्कार आरण्यकं जैमिनीय उपनिषदपि कथ्यते तर्हि तत्र तवल्कार आरण्यकस्य प्रवक्ता कः जैमिनी वर्तते एतस्य उत्तरं भवति जैमिनी तदनु तैत्तिरीयारण्यकस्य प्रवक्ता कः एतत्तु नाम इमे प्रश्नाः तु प्रमुखाः वर्तन्ते प्रवक्ता कः कति प्रपाठकाः सन्ति केन वेदेन सम्बद्धं वर्तते एतत् किञ्चित् भवताम् अवधानं भवेत् तैत्तिरीयारण्यकस्य प्रवक्ता कः अस्ति जैमिनी गुणाख्साङ्ख्यायन याज्ञवल्क्यः कठऋषिः वस्तुतः तैत्तिरीयारण्यकस्य प्रवक्ता वर्तते कठऋषिः तत्र सायणः अपि कथयति कठऋषिः एव तैत्तिरीयारण्यकस्य प्रवक्ता अस्ति इति ऐतरेय आरण्यकं कतिभिः भागैः विभक्तं नाम कति भागाः सन्ति ऐतरेयारण्यके 3 5 4 7 तर्हि ऐतरेयारण्यके प्रायः 5 भागाः सन्ति 5 भागेषु विभक्तं 5 भागैः विभक्तमस्ति इदम् आरण्यकम् एतस्य उत्तरं 5 इति भवति तदनन्तरं प्रश्नः अस्ति साङ्ख्यायन आरण्यके कति अध्यायाः वर्तन्ते साङ्ख्यायन आरण्यकं ऋग्वेदस्य अस्ति साङ्ख्यायन आरण्यकं तर्हि तत्र कति अध्यायाः अध्यायविषये अपि प्रश्नः भवति तर्हि तत्र साङ्ख्यायनारण्यकं वयं पश्यामः तर्हि तत्र 15 अध्यायाः सन्ति 15 अध्यायाः तत्र वर्तन्ते साङ्ख्यायन आरण्यके तदनु प्रश्नः अस्ति संहितोपनिषद् कस्य आरण्यकस्य अंशभूता वर्तते संहितोपनिषद् कस्य आरण्यकस्य अंशभूता भागत्वेन परिगण्यते बृहदारण्यकस्य तैत्तिरीयारण्यकस्य साङ्ख्यायनारण्यकस्य ऐतरेयारण्यकस्य तर्हि तत्र संहितोपनिषद् इति कथ्यते खलु साङ्ख्यायनारण्यकस्य विषयः अस्ति साङ्ख्यायनारण्यकस्य अंशभूता वर्तते तत्र साङ्ख्यायनारण्यकं कौशीतकी आरण्यकमपि कथ्यते तस्य नाम कौशीतकी आरण्यकम् अपि कथ्यते
तर्हि अत्र किञ्चित् भवन्तः लिखन्तु साङ्ख्यायन आरण्यकस्य तृतीय अध्यायतः षड् अध्यायपर्यन्तं कौशितकी उपनिषद 3 to 6 पर्यन्तं कौशितकी उपनिषद पुनः तत्र 7 तः 8 अध्यायपर्यन्तं यः भागः वर्तते तस्य नाम अस्ति संहितोपनिषत्। तर्हि संहितोपनिषत् साङ्ख्यायनारण्यकस्य अंशभूता अस्ति। महानारायणीय उपनिषद कस्य आरण्यकस्य अंशभूता वर्तते? महानारायणीय उपनिषद बृहदारण्यकस्य तैत्तिरीयारण्यकस्य पुनः साङ्ख्यायनारण्यकस्य ऐतरेयारण्यकस्य इति अस्ति। तर्हि महानारायणीय उपनिषद तैत्तिरीय आरण्यकस्य विषयः अस्ति। महानारायणीय उपनिषद तैत्तिरीयारण्यकस्य विषयः वर्तते। तदनु प्रश्नः अस्ति सूर्यनमस्कारः कस्य आरण्यकस्य विषयः अस्ति? सूर्यनमस्कारः। तर्हि सूर्यनमस्कारविषये सर्वे तु जानन्ति एव, प्राणायामः तु क्रियते एव। तर्हि सूर्यनमस्कारविषये कुत्र वर्णनं विद्यते? सूर्यनमस्कारस्य उल्लेखः कस्मिन् आरण्यके अस्ति? तदपि कदाचित् प्रश्नः भवितुमर्हति। तर्हि सूर्यनमस्कारः तु तैत्तिरीयारण्यके अस्ति। राजा बृहद्रथः केन उपदिष्टः आसीत्? राजा बृहद्रथः केन उपदिष्टः आसीत्? नाम राजा बृहद्रथस्य वैराग्यः आसीत्। तर्हि तत्र राजा बृहद्रथस्य वैराग्यसमये तस्य कृते उपदेशं कः दत्तवान्? तर्हि शाकायन्य इति एकः ऋषिः आसीत्, तेन एव राजा बृहद्रथः उपदिष्टः आसीत्। तर्हि एतस्य उत्तरं भवति शाकायन्येन इति। तदनन्तरं तवल्कारारण्यके कति अध्यायाः वर्तन्ते? तवल्कारारण्यके कति अध्यायाः सन्ति? तवल्कारारण्यक सामवेदस्य अस्ति। तर्हि तवल्कारारण्यकं वयं पश्यामः तर्हि तत्र 4 अध्यायाः वर्तन्ते। तवल्कारारण्यके 4 अध्यायाः वर्तन्ते। प्रत्येकम् अध्यायः अपि अनुवाक्यैः विभक्तः वर्तते। तदनु प्रश्नः अस्ति शुक्लयजुर्वेदस्य आरण्यकम् अस्ति। बृहदारण्यकं, तैत्तिरीयारण्यकं, साङ्ख्यायनारण्यकम्, ऐतरेयारण्यकं। पश्यतु, साङ्ख्यायन ऐतरेय तु ऋग्वेदस्य वर्तते, तर्हि एतत्तु न भवति। तैत्तिरीय अपि कृष्णयजुर्वेदस्य अस्ति, तर्हि बृहदारण्यकं शुक्लयजुर्वेदस्य विषयः अस्ति। तदनन्तरं गायत्री उपासना कस्य आरण्यकस्य विषयः? गायत्री उपासना कस्य आरण्यकस्य विषयः वर्तते? बृहदारण्यकस्य, तैत्तिरीयारण्यकस्य, पुनः साङ्ख्यायनारण्यकस्य, मैत्रायणी आरण्यकस्य। तर्हि गायत्री उपासना कुत्र वर्तते? मैत्रायणी आरण्यके गायत्री उपासना विषये वर्णनम् अस्ति, अतः तस्य विषयः वर्तते। एवं प्रकारेण इमे 25 प्रश्नाः परीक्षायै उपयोगिनः वर्तन्ते। सम्यक्तया भवन्तः पठन्तु। भवद्भ्यः सर्वेभ्यः अपि हार्दिक्यः शुभकामनाः। भवतां सर्वेषामपि मार्गदर्शनं प्रतिपुष्टिः च काम्यते। अस्तु मित्राणि, भवतां सर्वेषां कृते नैके धन्यवादाः। जयतु भारतं, जयतु संस्कृतं। वयं पुनर्मिलामः। यदि भवन्तः चिन्तयन्ति मम प्रयासः अन्येषां परीक्षार्थिनां कृते अपि उपयोगाय कल्पते, तर्हि भवन्तः अन्येभ्यः परीक्षार्थिभ्यः छात्रेभ्यश्च एतत् प्रेषयन्तु, अन्यांश्च प्रेरयन्तु। पुनर्मिलामः।